इषुभ्यो नम एभ्योऽस्तु योऽस्मान् द्वेष्टि यं वयं दुष्मस्तं वोजम्भे दद्मः उदीचेदिक्सोमोऽधिपति स्वयो रक्षिता शनिरिषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्योऽस्तु योऽस्मान् द्वेष्टि यं वयं दुष्मस्तं वोजम्भे दद्मः उदीचेदिक्सोमोऽधिपति स्वयो रक्षिता शनिरिषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्योऽस्तु योऽस्मान् द्वेष्टि यं वयं दुष्मस्तं वोजम्भे दद्मः ध्रुवादिग्विष्णुरधिपतिः कल्माशग्रीवो रक्षिता वीरुदैषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्योऽस्तु योऽस्मान् द्वेष्टि यं वयं दुष्मस्तं वोजम्भे दद्मः ऊर्ध्वादिग्बृहस्पतिरधिपतिः शुक्रो रक्षिता वर्षम् इषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्योऽस्तु योऽस्मान् द्वेष्टि यं वयं दुष्मस्तं वोजम्भे दद्मः ॐ उद्वयं तमसस्करिष्वः पश्यन्त उत्तरं देवं देवत्र सूर्यम् अगन्मज्योतिरुत्तमम् उदित्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्य वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तुषश्च स्वाहा तच्चक्षुर्देवहितं पुरस्तात्